अथ एकचत्वारिंशत्सर्गः आज्ञप्तुं राजवद्वाक्यं प्रतिकूलं निशाचरः अब्रवीत् परुषं वाक्यं मारीचो राक्षसाधिपम् केनायमुपदिष्टस्ते विनाशक पापकर्मणा सपुत्रस्य सराष्ट्रस्य सामात्यस्य निशाचरा कस्त्वया सुखिना राजन्नाभिनन्दति पापकृतु केनेदमुपदिष्टं ते मृत्युद्वारमुपायतः शत्रवस्तव निःशङ्कं हीनवीर्यानिशाचराः इच्छन्ति त्वां विनश्यन्तमुपरुद्धं बलीयसा केनेदमुपदिष्टं ते क्षुद्रेणाहितवादिना यस्त्वामिश्चत् नश्यन्तं स्वकृतेन निशाचरा वध्या खलु न कन्यन्ते सचिवास्तव रावण ये त्वामुत्पथमारूढं न निगृह्णन्ति सर्वसखा आमात्यैः कामवृत्तो हि राजा का पथमाश्रितः निग्राह्य सर्वदा सद्भिर्न निगृह्यसि धर्मबद्धं च कामं च यशश्च जयतां वरां स्वामी प्रसादः सचिवाः प्राप्नुवन्ति निशाचरा विपर्यये तु तत्सर्वं व्यर्थं भवति रावण व्यसनं स्वामी वैकुण्ठ्यात् प्राप्नुवन्नेतरे जनाः राजमूलो हि धर्मश्च जयश्च जयतां वरा तस्मात् सर्वास्त्ववस्तासु रक्षितव्या नराधिपाः राज्यं पालयितुं शक्यं न तीक्ष्णेन निशाचरं न चापि प्रतिकूलेन नाविनीतेन राक्षसं ये तीक्ष्णमन्त्राः सचिवा भज्यन्ते सकतेन वै विषमे तु रगाः शीघ्राः मन्थसारथयो यथा भगवः साधवो लोके युक्ता धर्ममनुष्ठिताः परेषामपराधेन विनष्टाः सपरिश्चताः स्वामिनः प्रतिकूलेन प्रजास्तीक्ष्णेन रावण रक्षमाणा न वर्तन्ते मेषाकोमायिना यथा अवश्यं विनशिष्यन्ति सर्वे रावणराक्षसाः येषां त्वं कर्कसो राजा दुर्भूर्तिरजितेन्द्रियः तदिदं काकतालीयं घोरमासाधितं मया अत्र किं शोचनीयस्त्वं ससैन्यो विनशिष्यति मां निहत्य तु रामस्तु न चिरात् त्वां वधिष्यति अनेन कृतकृत्योऽस्मि म्रियेयं मरिणा हतः दर्शनादेव रामस्य कथं मामवधारय आत्मानं च कथं विद्धि कृत्वा सीतां सबान्धवम् आनयिष्यसि चेत् सीतामाश्रमासहितो मया नैव त्वमसि नाहं च नैव लङ्कान राक्षसाः निवार्यमाणस्तु मया हितैषिणा न मृष्यसि वाक्यमिदं निशाचरा परीतकल्पाकि गतायुषो नरा हितं न गृह्णन्ति सुहृद्भिरीरितम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे एकचत्वारिंशत् सर्गः।